पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकम् रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनम् वक्रतुण्डं व्यव्यनण्डम् अपूर्वमङ्गलस्पर्शनम् लम्बोदरं पीताम्बरं नमामि हे रोमुहर्षणम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् पूर्तिं चराचर हृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनम् प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तेजं कविराजं योगिजन्नात्मकारकम् शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकम् विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकम् ततश्च भल्लालेश्वरम् अस्ति वरदाविनायकम् पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजम् विघ्नेश्वरं महागणपतिं नमामि अष्टदेवम् हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् लभते वरं चरीत्यार्थी लभते भेमम् विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदास भजति त्वाम् इति श्रीकृष्णदासः विरचित श्री गणपति रक्षा कवचम्।